मधुमन्तं पदे क्षेत्रस्य क्षेत्रस्य पदे मधुमन्तं पदे मधुमन्तं मधुमन्तं पदे पदे मधुमन्तमूर्तिमूर्तिं मधुमन्तं पदे पदे मधुमन्तमूर्तिं मधुमन्तमूर्तिमूर्तिं मधुमन्तं मधुमन्तमूर्तिं वेदभेदमूर्तिं मधुमन्तं मधुमन्तमूर्तिं वेदः मधुमन्तमिति मधुमन्तम् मूर्तिं धेनुर्धेनुरोर्मिमूर्तिं धेनुरिदेवधेनुरोर्मिमूर्तिं धेनुरिवा धेनुरिदेव धेनुर्धेनुरिवपयः पय इव धेनुर्धेनुरिवपयः इव पयः पय इवेव पयो अस्मासु पय इवेव पयो अस्मासु पयो अस्मासु पयः पयो अस्मासु धुक्ष्मस्मासु पयः पयो अस्मासु धुक्ष्मास्मासु धुक्ष्मा धुक्ष्मेति धुक्ष्मा मधुश्चतं घृतं घृतं मधुश्चतं मधुश्चतं घृतमिवेव घृतं मधुश्चतं घृतमिव मधुश्चतमिति मधुश्चतं घृतमिवेव घृतं घृतमिव सुपोतमिव घृतं घृतमिव सुपोतम् सुपोतमिवेव सुपोतमृतस्य तस्य सुपोतमिवेव सुपोतमृतस्य सुपोतमृतस्य तस्य सुपोतमं सुपोतमृतस्य नोतमृतस्य सुपोतमं सुपोतमृतस्य नः सुपोतमिति सुपोतम् ऋतस्य नोतमृतस्य तस्य नः पतयः पतयो नृतस्य तस्य नः पतयः नः पतयः पतयो नो नः पतयो गृणयन्तु गृणयन्तु पतयो नो नः पतयो गृणयन्तु पतयो गृणयन्तु गृणयन्तु पतयः पतयो गृणयन्तु गृणयन्तीति गृणयन्तु अग्नेन जनयाग्नेन सुपथा सुपथा नयाग्नेन सुपथा नय सुपथा सुपथा नय नय सुपथा राजे राजे सुपथा नय नय सुपथा राजे सुपथा राजे राजे सुपथा सुपथा राजे अस्मान् अस्मान् राजे सुपथा सुपथा राजे अस्मान् सुपथेति सुपथा राजे अस्मान् अस्मान् राजे राजे अस्मान् विश्वानि विश्वान् यस्मान् राजे राजे अस्मान् विश्वानि अस्मान् विश्वानि विश्वान् यस्मान् अस्मान् विश्वानि देव देव विश्वान् यस्मान् अस्मान् विश्वानि देव विश्वानि देव देव विश्वानि विश्वानि देव भजुनानि भजुनानि देव विश्वानि विश्वानि देव भजुनानि देव भजुनानि भजुनानि देव देव भजुनानि विद्वान् विद्वान् भजुनानि देव देव भजुनानि विद्वान् भजुनानि विद्वान् विद्वान् भजुनानि भजुनानि विद्वान् विद्वानिति विद्वान् युयोध्यस्मदस्मद्युयोधियुयोध्यस्मज्जुहुराणञ्जुहुराणमस्मद्युयोधियुयोध्यस्मज्जुहुराणम् अस्मज्जुहुराणञ्जुहुराणमस्मदस्मज्जुहुराणमेन एनो जुहुराणमस्मदस्मज्जुहुराणमेनः जुहुराणमेन एनो जुहुराणञ्जुहुराणमेनो भूयिष्ठां भूयिष्ठामेनो जुहुराणञ्जुहुराणमेनो भूयिष्ठाम् येनो भूयिष्ठां भूयिष्ठामेन एनो भूयिष्ठां ते दे भूयिष्ठामेन एनो भूयिष्ठां ते भूयिष्ठां ते दे भूयिष्ठां भूयिष्ठां ते नमहुक्तिं ते भूयिष्ठां भूयिष्ठां ते नमहुक्तिं नमहुक्तिं ते दे नमहुक्तिं विधेम विधेम नमहुक्तिं ते दे नमहुक्तिं विधेम नमहुक्तिं विधेम विधेम नमहुक्तिं विधेम नमहुक्तिमिति नमः उक्तिं विधेमेति विधेम
देवानामप्यपि देवानामपि देवानामप्यपि देवानामपि पन्थामपि देवानामपि पन्थामप्यपि पन्थामप्यपि